ॐ श्रौत्रार्हन्ति चणैर्गुणैर्महर्षिभिरहृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते आत्मने पदप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे अष्टमः पाठः गतपाठः प्रवृत्तः अभूत्। अस्मिन् अष्टमे पाठे तत्र सर्वादौ तावत् समोगम्यरुचिभ्याम् इत्यत्र दलप्रयोजनं दृष्टम्। अकर्मकाभ्यां किं ग्रामं सङ्गच्छति नाम अकर्मकत्वमेव अत्र धातोः अपेक्षितं भवति। सम उपसर्गपूर्वकयोः गम् अपि च ऋ अनयोः। ततः सङ्गच्छति इत्यादीनि रूपाणि अस्माभिः तत्र साधितानि। तदनन्तरम् अत्र वार्तिकान्तरं पठितं विधिप्रच्छिस्वरदीनामुपसङ्ख्यानम् इति। तत्रोक्तं वेत्तेरेव ग्रहणं प्रकृते भवति इति। संवित्ते संविदाते इति एकवचने द्विवचने च लटि रूपद्वयं दृष्ट्वा ततः परं वेत्तेर्विभाषा इति सूत्रम् अस्माभिः पठितम्। तस्य अर्थः दृष्टः। वेत्तेः परस्य झादेशस्य आतः रुडागमः वा स्यात् इति। संविद्रते संविदते ततः पृच्छधातोः सम्पृच्छते संस्वरते इति सुरु इति धातोः। नाम वार्तिकस्य इमानि उदाहरणानि क्रमशः अत्र उक्तानि। ततः अग्रे अस्माभिः वार्तिकं पठितम्। अर्तिषु दृशिभ्यश्चेति वक्तव्यम्। आम्, तदेव। नाम केचन एतद् वार्तिकद्वयसमावेशेन एतत् सूत्रं पठन्ति। तावान् सूत्रपाठे भेदः दृश्यते। अस्तु। ततः अस्य वार्तिकस्य उदाहरणानि दृष्टानि। तत्र स्पष्टार्थमुक्तम्। अर्तीति द्वयोर्ग्रहणं नाम भौवादिकस्यापि जुहोत्यादिकस्यापि। ततः अङ्विधौ तु इयर्तेरेव इत्युक्तम्। अर्तिविपर्तयोश्च इत्यत्र। अतः तत्र बहुवादिकस्य ग्रहणं न भवति इति। अर्तिविपर्तयोश्च इति न सर्तिशास्त्यर्तिभ्यश्च इत्यत्र। ततः माङयोगे लुङि विशेषः दृष्टः। मा स्मृता मा स्मृशातां मा स्मृशता इति। तदभावे तु क्षन्तव्य माङः अभावे तु समार्ता समार्षातां समार्षता इत्यादीनि रूपाणि दृष्टानि। ततः जौहोत्यादिकस्य तत्र उक्तम् इयर्तेस्तु मा समरत मा समरेतां मा समरन्त इति। माङयोगे तदभावे सस्मरत नैव। एवं समरत समारेतां समारन्त। एवं खलु। समरत इति न समारत इति अस्ति तत्र मूले। समारत समारेतां समारन्त इत्येतत्।
ततः समुपसर्गपूर्वकात् श्रुधातोः अपि संशृणुते इत्यादि रूपाणि साधितानि, सम्पश्यते, दृशधातोः सम्पश्यते इत्यादीनि अपि रूपाणि साधितानि। अत्रापि अकर्मकात् इति सम्बध्यते एव। अतः तत्र उक्तमग्रे अतएव रक्षांसि इति पुरारि संशृणुमहे इति मुरारिप्रयोगः प्रामादिकः इत्याहुः इति कथयन्ति। अध्याहारो वा इति कथयद्भ्यः इति नाम इति कथयद्भ्यः नाम तत्र एतत् पदद्वयस्य अध्याहारं कृत्वा सङ्गतिः कर्तव्या। नाम रक्षांसि इति कथयद्भ्यः पुरा संशृणुमहेः इत्यत्र कथने एव रक्षासमन्वितत्वात् शुभः अकर्मकत्वात् आत्मनेपदत्वं भवितुम् अर्हति इति अस्माभिः अत्र व्याख्याने ज्ञातम्। ततः विशिष्टा कारिका पठितुम् आरब्धा। तत्र मूले उक्तं यत् अथास्मिन् अकर्मक अधिकारे हनिगम्यादीनां कथम् अकर्मकत्वम् इति चेत् शृणु। धातोरर्थान्तरे वृत्तेऽर्थात्वर्थेनोपसङ्ग्रहात् प्रसिद्धेरविवक्षात् कर्मणो अकर्मिका क्रिया इति चतुर्भिः प्रकारैः सकर्मका अपि धातवः अकर्मकाः सम्पद्यन्ते इति तत्र पठितम्। एषा कारिका अस्माभिः पठ्यमाना वर्तते। अस्याः तत्र कारिकायाः मध्ये 4 कारणानि उक्तानि सन्ति। नाम 4 वाक्यानि अत्र अवान्तरवाक्यानि सम्पद्यन्ते। येषां कारणात् सकर्मकोऽपि अकर्मकः सम्पद्यते धातुः। धातोरर्थान्तरे वृत्तेः तस्य उदाहरणं दृष्टं। भारं वहति भारं नदी वहति। अत्र उभयत्रापि वह धातोः अर्थभेदः वर्तते। अतः वहति भारम् इत्यत्र सकर्मकत्वम्, अर्थभेदे सति स्यन्दनानुकूलव्यापारे सति नदी वहति इत्यत्र अकर्मकत्वं, स्यन्दते इत्यर्थः इति उक्तम्। धात्वर्थेनोपसङ्ग्रहात् इत्येतस्य उदाहरणद्वयं दृष्टं। जीवति नृत्यति इति। प्रसिद्धेर्यथा मेघो वर्षति इति अत्र इदं च उदाहरणं दृष्टम्। अविवक्षातः कारकाणि क्षन्तव्यम्। अविवक्षातः अपि सकर्मकस्य अकर्मकत्वं सम्पद्यते इति अयं विषयः अस्माभिः पठनीयः वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। वहति भारमिति प्रापयति इत्यर्थः। अत्र सकर्मकत्वमिति भावः। अस्य अर्थान्तरे क्वचित् अकर्मकत्वमुदाहरति। नदी वहति इति, स्यन्दते इति, प्रस्रवति इत्यर्थः। धात्वर्थोपसङ्ग्रहे उदाहरति। जीवतीति, नृत्यतीति, जीवेः प्राणधारणमर्थः। नृतेस्त्वङ्गविक्षेपः। उभयत्रापि कर्मणो धात्वर्थान्तरभावान्न सकर्मकत्वमिति सुपात्मनः क्यचिदिति सूत्रे भाष्ये स्पष्टम्। मेघो वर्षति इति वर्षणकर्मणो जलस्य प्रसिद्धत्वाद् अकर्मकत्वम् इति एतावत् पर्यन्तः च व्याख्याभागः अस्माभिः गते पाठे पठितः। अयम् अस्मत्क्रमे 8मः पाठः आत्मनेपदप्रकरणस्यास्य प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे आत्मनेपदप्रकरणस्यास्य तत्र 9मः पाठः आरब्धो भवति। अत्र अग्रे वयं पठामः। तदेव नाम धातोरर्थान्तरे वृत्ते इत्यादि कारिकायाः 4थः घट्टः विचारणीयः अस्ति। तत्र कर्मणः अविवक्षातः यथा, कर्मणः अविवक्षातः अपि अकर्मकत्वं जायते।
हितान् यः सन् शृणुते स किं प्रभुः। यः हितान् एव न शृणोति सः किं प्रभुः, सः कुत्सितः प्रभुः, कुत्सितः राजा भवति। किमः क्षेपे इति समासः अस्ति, किं प्रभुः इत्यत्र। अस्तु, व्याख्याता अत्र कथयति हितान् यः कथयति हितात् पुरुषात्। एवमेव अत्र हितान् इति न क्षन्तव्यः, हितात् न एवं विग्रहः वर्तते। अतः अत्र हितशब्दस्य पुल्लिङ्गे द्वितीया बहुवचनम् अस्ति इति तु न भ्रमितव्यम्। अत्र तु हितशब्दस्य पञ्चमी विभक्तेः एकवचनम् अस्ति। सम्यक् कथयति हितात् पुरुषात् यो न संशृणुते स्वहितं न मन्यते सः किं प्रभुः। खलु नाम तस्य कृते यः हितकरः वर्तते जनः, तस्मात् उक्तम् अथवा तेन तस्मात् परामृष्टं किमपि यदि जातं वर्तते, कश्चन परामर्शः तेन दत्तः, तन्न शृणुते, तत्र नाम तन्न मन्यते, न इदं नास्ति, इदं सम्यक् नास्ति इति सर्वदा एवमेव वदेत्। सः किं प्रभुः, कुत्सितः इत्यर्थः। नाम सः कुत्सितः प्रभुः नाम स्वामी अथवा राजा भवति इति। अत्र स्वहितस्य वस्तुतः कर्मत्वे अपि तद अविवक्षया अकर्मकत्वम् इति भावः। एवं खलु कर्मणः अत्र अविवक्षा भवति, अन्तर्निहितस्य कर्मविशेषस्य अविवक्षा प्रकृते भवति। एवं खलु एवञ्च अस्मिन् अस्तु अस्य एकम् उदाहरणम् अविवक्षितम् इत्यस्य अन्यदपि उदाहरणं मया सरलम् अपि कदाचित् उक्तमासीत्, पुनः आवर्तयन्नस्मि। देवदत्तः पचति तावदेव। एवं खलु कोऽर्थः नाम तत्र देवदत्तः ओदनादिकं किमपि पचति, सत्यं देवदत्तः तण्डुलं पचति, अतः देवदत्तः ओदनं यच्छति किमपि, तत्र ओदनरूपस्य कर्मणः अविवक्षा अस्ति, प्रयोक्तुः वक्तुं नेच्छति, एतावदेव देवदत्तः पचति। अतः कर्मणः अविवक्षयैव पचधातुः अत्र अकर्मकः सम्पद्यते। एषापि अस्ति व्यवस्था। हितान्न यः संशृणुते स किं प्रभुः इत्यत्रापि तथैव। एवं खलु इति कश्चन विशेषः अत्र वर्तते। अग्रे कथयति एवञ्च अस्मिन् अकर्मकाधिकारे, नाम तत्र अकर्मकाच्च इत्यतः तदेव समूहं रुच्छभ्याम् इति सूत्रं यावत् तस्य वार्तिकानि च सर्वाणि यानि पठितानि, तत्र अकर्मकादेव परतः आत्मनेपदत्वम् इति पठितं खलु। यदि हनिगम्यादीनां सतोऽपि कर्मणः अविवक्षया, नाम कर्मणः अविवक्षया अकर्मकत्वं सिद्धम् इति बोध्यम्। आम्, सर्वत्र अविवक्षयैव कथयन्नस्ति व्याख्याता तत्र अकर्मकत्वम्। कथयति अकर्मकत्वनिर्णयोऽयं लःकर्मणि इत्यादौ उपयुज्यते। एवं खलु लःकर्मणि चाभावे च कर्मकेभ्यः इति उच्यते खलु। लकाराः कर्मणि कर्तरि च भवन्ति सकर्मकेभ्यः, कर्मणि भावे कर्तरि च भवन्ति अकर्मकेभ्यः इत्युच्यते खलु। तर्हि प्रकृते धातुः अकर्मकः यदि, तर्हि तस्मात् लकारः कर्तरि अथवा भावे एव भविष्यति इति अकर्मकत्वस्य प्रयोजनं
भवति। तत्र अस्य अकर्मकत्वस्य प्रयोगः उपयोगः लक्कर्मणि इति सूत्र सङ्गतिवेलायाम् अथवा सूत्रप्रतिपादनवेलायां भवति। यतः पूर्वं सर्वत्र अस्माभिः कृतमेव एवं खलु। अपि च लक्ष्यम् अपि कारणं भवत्येव। प्रयुक्ताः प्रयोगाः तथा सन्ति, अतः तस्य व्यवस्था, तस्य अन्वाख्यानम् एव इदं सर्वम् एवं खलु। ततः अग्रे किमस्ति इति पश्यामः। अग्रे वार्तिकमस्ति। व्याख्याता इङ्गितं करोति उपसर्गादस्त्यूह्योर्वेति। मूले पश्यामश्चेत् उपसर्गादस्त्यूह्योर्वेति वाच्यम् इत्यस्ति। तत्र उपसर्गात् इति पञ्चम्यन्तं भवति। पञ्चमी विभक्तेः एकवचनान्तं भवति। अस्त्यूह्योः इत्यत्र तदिदं द्विवचनान्तं भवति। सप्तमी विभक्तेः द्विवचनान्तं। नैव अस्त्यूह्योः षष्ठी चेत् पञ्चम्यर्थे षष्ठी वक्तव्या। वाच्यं वक्तव्यं। व्याख्याता कथयति किं वक्तव्यम्? आत्मनेपदमिति शेषः। तर्हि कः अत्र वार्तिकस्य अर्थः ज्ञातव्यः। नाम उपसर्गात् परतः अस् धातुः अथवा ऊह इति धातुः, अस् भुवि ऊह वितर्के एवं खलु। तर्हि आभ्यां द्वाभ्यां धातुभ्याम् आत्मनेपदप्रत्ययः विकल्पेन अस्त्यूह्योर्वेति वाच्यं वा विकल्पेन भवति। अकर्मकादिति निवृत्तम्। अकर्मकादित्येतस्य सम्बन्धः अत्र नास्ति व्याख्यानबलेनैव। तच्च कथयति व्याख्याता, कथयति कारणं सोपसर्गयोः अस्त्यूह्योः सकर्मकत्वनियमादिति भावः एवं खलु इति अस्ति। यतः उपसर्गः अत्र यदि उपयुज्यते तदा अकर्मकत्वात् नाम अनयोः सकर्मकत्वं भवति। तर्हि पूर्वमपि सङ्गच्छते इत्यादिषु उपसर्गः योजितः एव खलु। इति चेत् तत्र अकर्मकत्वम् उक्तमेव अविवक्षातः इति। अथवा अन्यानि अपि कारणानि तत्र धातोरर्थान्तरे वृत्तेः इत्यादीनि अन्यानि अपि तत्र कारणानि यदि दृश्यमानानि सन्ति तर्हि तानि कारणानि गृहीत्वा अपि चतुर्षु कारणेषु कस्यचित् अन्यतमस्य कारणस्य ग्रहणं कृत्वा तत्र अकर्मकत्वं वक्तुं शक्नुमः। व्याख्यातुः अनुसारं तु सर्वत्र अविवक्षातः अकर्मकत्वम् अस्ति, कर्मणः अविवक्षातः अकर्मकत्वम् अस्ति इति तु अस्माभिः पठितमेव। समीचीनम्। ततः उदाहरणानि पश्यामः। तत्र निरस्यते तर्हि असभुवि इति नास्ति, असुक्षेपणे इति अस्ति। मया पूर्वं भ्रमवशात् भुवि इत्युक्तं, तथा असुक्षेपणे इत्येतस्य अत्र ग्रहणं सम्यक्। निरस्यते रूपाणि आदौ वदामः। लटि परस्मैपदपक्षे निरस्यति निरस्यतः निरस्यन्ति, निरस्यसि निरस्यथः निरस्यथः, निरस्यामि निरस्यावः निरस्यामः। आत्मनेपदपक्षे निरस्यते निरस्येते निरस्यन्ते, निरस्यसे निरस्येथे निरस्यध्वे, निरस्ये निरस्यावहे, क्षन्तव्यं, सत्यं, सम्यगेव, निरस्ये निरस्यावहे निरस्यामहे एवं खलु।
ततः अग्रे भवति लिट् लकारः। तत्र परस्मैपदपक्षे आदौ वयं वदामः निरास निरसतुः निरसुः एवं खलु। निरसित निरसतुः निरस नैव तथा न। निरास निरासतुः निरासुः निरासित निरासतुः निरास निरास निरासिव निरासिम। आत्मनेपदपक्षे निरासे निरासाते निरासिरे निरासिषे निरासाथे निरासिध्वे निरासे निरासिवहे निरासिमहे। लुटि परस्मैपदपक्षे निरसिता निरसितारौ निरसितारः निरसितासि निरसितास्थः निरसितास्थ निरसितास्मि निरसितास्वः निरसितास्मः। लृटि अनैव आत्मनेपदपक्षे लुटि निरसिता निरसितारौ निरसितारः निरसितासे निरसितासाथे निरसिताध्वे निरसिताहे निरसितास्वहे निरसितास्महे। लृटि परस्मैपदपक्षे निरसिष्यति निरसिष्यतः निरसिष्यन्ति निरसिष्यसि निरसिष्यथः निरसिष्यथ निरसिष्यामि निरसिष्यावः निरसिष्यामः। आत्मनेपदपक्षे निरसिष्यते निरसिष्येते निरसिष्यन्ते निरसिष्यसे निरसिष्येथे निरसिष्यध्वे निरसिष्ये निरसिष्यावहे निरसिष्यामहे। लोटि निरस्यतु निरस्यतात् निरस्यतां निरस्यन्तु। दैवादिकः खलु अयं धातुः, अतः शनः श्रवणं भवति। अस्तु, मध्यमपुरुषे निरस्य निरस्यतात् निरस्यतन् निरस्यत निरस्यानि निरस्याव निरस्याम। आत्मनेपदपक्षे निरस्यतां निरस्येतां निरस्यन्तां निरस्यस्व निरस्येथां निरस्यध्वं निरस्यै निरस्यावहै निरस्यामहै। लङि निरास्यत् निरास्यतां निरास्यन् निरास्यः निरास्यतं निरास्यत निरास्यं निरास्याव निरास्याम। आडागमः स्मर्तव्यः। ततः आत्मनेपदपक्षे निरास्यत निरास्येतां निरास्यन्त निरास्यथाः निरास्येथां निरास्यध्वं निरास्ये निरास्यावहि निरास्यामहि। ततः विधिलिङि परस्मैपदपक्षे निरस्येत् निरस्येतां निरस्येयुः निरस्येः निरस्येतं निरस्येत निरस्येयं निरस्येव निरस्येम। आत्मनेपदपक्षे निरस्येत निरस्येयातां निरस्येरन् निरस्येथाः निरस्येयाथां निरस्येध्वं निरस्येय निरस्येवहि निरस्येमहि। ततः आशीर्लिङि परस्मैपदपक्षे निरस्यात् निरस्यास्तां निरस्यासुः निरस्याः निरस्यास्तन् निरस्यास्त निरस्यासं निरस्यास्व निरस्यास्म। आत्मनेपदपक्षे निरसिशीष्ट निरसिशीयास्तां निरसिशीरन् निरसिशीष्ठाः निरसिशीयास्तां निरसिशीध्वं निरसिशीय निरसिशीवहि निरसिशीमहि। ततः लुङि परस्मैपदपक्षे तत्र निरसीत निरसिष्टां निरसिषुः निरसीः निरसिष्टं निरसिष्ट निरसिषं निरसिष्व निरसिष्म। आत्मनेपदपक्षे निरस्त निरासातां निरासत निरस्थाः निरासाथां निराध्वं निराध्वं निरासे निरासावहि निरासामहि निरासे निरास्वहि निरास्महि इति एवं रूपाणि स्युः इति चिन्तयामि। अस्तु, लृङि परस्मैपदपक्षे निराशिष्यत् निराशिष्यतां निराशिष्यन् निराशिष्यः निराशिष्यतं निराशिष्यत निराशिष्यं निराशिष्याव निराशिष्याम। लुङादौ क्वचित् दोषः कृतः स्यात् तर्हि भवन्तः परिष्कुर्वन्तु इति प्रार्थये। अस्तु, ऊहधातोः विषये अपि तथैव खलु। सोपसर्गस्य
विकल्पेन तत्र आत्मनेपदं भवति। अतः मूले तत्र परस्मैपदपक्षे समूहति इति रूपं दत्तमस्ति, सम् इति उपसर्गः स्वीकृतः वर्तते। आत्मनेपदपक्षे तु समूहते इति च दत्तं वर्तते। वस्तुतः अयं बहुवादिकः धातुः आत्मनेपदी एव भवति तत्र, परन्तु प्रकृते उपसर्गपूर्वकतया विकल्पः भवति। तत्र लटि परस्मैपदपक्षे समूहति, समूहतः, समूहन्ति, समूहसि, समूहत्थः, समूहथ, समूहामि, समूहावः, समूहामः। आत्मनेपदपक्षे समूहते, समूहेते, समूहन्ते, समूहसे, समूहेथे, समूहध्वे, समूहे, समूहावहे, समूहामहे। ततः लिटि परस्मैपदपक्षे समूहाञ्चकार, तदेव इजादिः गुरुमाश्च, अतः आमः आम् प्रत्ययः भवति, ततः गृभस्थिनाम् अनुप्रयोगः भविष्यति। लिटि परस्मैपदपक्षे समूहाञ्चकार, समूहाञ्चक्रतुः, समूहाञ्चक्रुः, समूहाञ्चकर्थ, समूहाञ्चक्रतुः, समूहाञ्चक्र, समूहाञ्चकार, समूहाञ्चकर, समूहाञ्चकृभ, समूहाञ्चकृम। भुविलिटि समूहां बभूव, समूहां बभूवतुः, समूहां बभूवुः, समूहां बभूविथ, समूहां बभूवथुः, समूहां बभूव, समूहां बभूव, समूहां बभूविव, समूहां बभूविम। असिलिटि समूहामासा, समूहामासतुः, समूहामासुः, समूहामासिथ, समूहामासथुः, समूहामासा, समूहामासा, समूहामासिव, समूहामासिम। ततः आत्मनेपदपक्षे समूहाञ्चक्रे, समूहाञ्चक्राते, समूहाञ्चक्रिरे, समूहाञ्चकृषे, समूहाञ्चक्राथे, समूहाञ्चकृड्ढे, समूहाञ्चक्रे, समूहाञ्चकृवहे, समूहाञ्चकृमहे। लुटि परस्मैपदपक्षे समूहिता, समूहितारौ, समूहितारः, समूहितासि, समूहितास्थः, समूहितास्था, समूहितास्मि, समूहितास्वः, समूहितास्मः। आत्मनेपदपक्षे समूहिता, समूहितारौ, समूहितारः, समूहितासे, समूहितासाथे, समूहिताध्वे, समूहिताहे, समूहितास्वहे, समूहितास्महे। ततः लृटि परस्मैपदपक्षे समूहिष्यति, समूहिष्यतः, समूहिष्यन्ति, समूहिष्यसि, समूहिष्यत्थः, समूहिष्यथ, समूहिष्यामि, समूहिष्यावः, समूहिष्यामः। आत्मनेपदपक्षे समूहिष्यते, समूहिष्येते, समूहिष्यन्ते, समूहिष्यसे, समूहिष्येथे, समूहिष्यध्वे, समूहिष्ये, समूहिष्यावहे, समूहिष्यामहे। ततः लोटि परस्मैपदपक्षे समूहतु, समूहतात्, समूहतां, समूहन्तु, समूह, समूहतात्, समूहतं, समूहत, समूहानि, समूहाव, समूहाम। आत्मनेपदपक्षे समूहतां, समूहेतां, समूहन्तां, समूहस्व, समूहेतां, समूहध्वं, समूहै, समूहावहै, समूहामहै। ततः लङि परस्मैपदपक्षे समौहत्, समौहतां, समौहन्, समौहः, समौहतं, समौहत, समौहं, समौहव, समौहम। आटश्च आडजादिनाम् इति स्मर्तव्यम्, आडजादिनाम् आटश्च इति स्मर्तव्यम्। ततः आत्मनेपदपक्षे समौहता, समौहेतां, समौहन्त, समौहताः, समौहेतां, समौहध्वं, समौहे, समौहावहि, समौहामहि। विधिनी परस्मैपदपक्षे समूहेत्, समूहेतां, समूहेयुः, समूहेः, समूहेतं, समूहेता, समूहेयं, समूहेव, समूहेम। आत्मनेपदपक्षे समूहेता, समूहेयातां, समूहेरन्, समूहेथाः, समूहेयाथां, समूहेध्वं,
समूहेय समूहेवहि समूहेमहि। ततः आशीलिङ्गे परस्मैपदपक्षे समूह्यात् समूह्यास्तां समूह्यासुः समूह्याः समूह्यास्तं समूह्यास्ता समूह्यासं समूह्यास्व समूह्यास्म। आत्मनेपदपक्षे समूहिशीष्ट समूहिषीयास्तां समूहिषीर्न् समूहिशीष्ठाः समूहिषीयास्तां समूहिषीढ्वम् समूहिषीय समूहिषीवहि समूहिष्यिमहि। ततः लुङि परस्मैपदपक्षे समौहीत समौहिष्टां समौहिषुः समौहीः समौहिष्टं समौहिष्टा समौहिषं समौहिष्व समौहिष्म। आत्मनेपदपक्षे समौहिष्ट समौहिषातां समौहिषत समौहिष्ठाः समौहिषाथां समौहिढ्वम् समौहिषी समौहिष्वहि समौहिष्महि। ततः लृङि परस्मैपदपक्षे समौहिष्यत् समौहिष्यतां समौहिष्यन् समौहिष्यः समौहिष्यतं समौहिष्यत समौहिष्यं समौहिष्याव समौहिष्याम। आत्मनेपदपक्षे समौहिष्यत समौहिष्येतां समौहिष्यन्त समौहिष्यथाः समौहिष्येथां समौहिष्यध्वम् समौहिष्ये समौहिष्यावहि समौहिष्यामहि इति अत्र इमानि रूपाणि भवन्ति। समीचीनं। ततः अधुना अग्रे सूत्रं वर्तते, सूत्रं पठनीयं वर्तते। व्याख्याता इङ्गितं करोति उपसर्गात् ह्रस्व ऊहतेः एवं मूलेपि सूत्रं व्याख्यात्रापि समग्रं सूत्रम् उक्तमस्ति। उपसर्गात् ह्रस्व ऊहतेः इदं तु साप्तमिकं सूत्रं वर्तते, सप्तमाध्यायस्थं सूत्रं वर्तते। एवम् अस्माभिः आशीर्लिङि रूपाणि उक्तानि खलु। तत्र उकारः ह्रस्वः वा दीर्घो वा इति चेत् मया क्वचित् दीर्घः उच्चारितः यदि तर्हि सः दोषः, ह्रस्वः एव। अतः तदर्थम् अग्रे सूत्रमधुना पठ्यमानम् अस्ति। उपसर्गात् इति पञ्चम्यन्तं भवति, ह्रस्वः इति विधीयमानं प्रथमान्तं भवति, ऊहतेः इति तत्र पञ्चम्यन्तं षष्ठ्यन्तं भवति, ऊहतेः इति। सम्यक् व्याख्याता कथयति यादौक्ङिति शेषपूरणं मूले उक्तं खलु। यादौक्ङिति कोऽर्थः? उपसर्गात् परतः ऊहधातोः ह्रस्वः भवति यदि ऊहधातुः परतः यादिः ङित् प्रत्ययः भवति तर्हि। कथमेतावान् अर्थः लभ्यते? तत्र कथयति व्याख्याता अयङ् इति इत्यतस्तदनुवृत्तेरिति भावः। नाम इत एव इ इत्यपि अनुवर्तते, ङिति इत्यपि अनुवर्तते इति भावः। प्रयोगं कथयति ब्रह्म समूह्यात् इति मूले उक्तं खलु। ब्रह्म समूह्यात् कथयति ऊहवितर्के सम्यक् विचारयेत् इत्यर्थः। कथयति अत्र आशीर्लिङि यासुटः कित्वेन ऊकारस्य ह्रस्वः। एवं खलु रूपाणि तु उक्तान्येव अस्माभिः। अतः ह्रस्व उकारोपेतानि रूपाणि एव समूह्यात् समूह्यास्तां समूह्यासुः समूह्याः समूह्यास्तं समूह्यास्त समूह्यासं समूह्यास्व समूह्यास्म इत्यादीनि रूपाणि ह्रस्वोकारसमन्वितान्येव वक्तव्यानि। सम्यक्। ततः
अग्निं समुह्य इति उदाहरणान्तरमपि दत्तमस्ति खलु. कथयति परितः संमृज्य इत्यर्थः. कथयति क्त्वादेशस्य ल्यपः कित्वमिति भावः. स्थानिवद्भावेन ल्यवपि कित्वं भजते. सः ल्यप् यकारादिस्तु अस्ति एव, स्थानिवद्भावेन कित्वमपि लभ्यते. अतः अपेक्षितं सर्वमपि भवति इति कृत्वा समुह्य इत्येव भवति. समूह्य इति न भवति इति भावः. समीचीनम्. इति ऊहधातोः ह्रस्वविशेषं साप्तमिकम् उक्त्वा ततः परं पुनः अधुना आत्मनेपदप्रकरणं प्रविशति. व्याख्याता इङ्गितं करोति सूत्रं प्रति निसमुपवि. मूलं पश्यामश्चेत् निसमुपविभ्यो ह्वः इति अस्ति सूत्रम्. तत्र निसमुपविभ्यः इति पञ्चम्यन्तं, ह्वः इत्यपि पञ्चम्यन्तं. निश्च संच उपश्च विश्च निसमुपवयः तेभ्यः निसमुपविभ्यः इति इतरेतरयोगद्वन्द्वः अत्र भवति. व्याख्याता कथयति ह्वेयः कृतात्वस्य ह्व इति पञ्चम्यन्तं. ञकारस्य तु इतसंज्ञा भवति. एकारस्य कृतात्वस्य पञ्चम्यन्तं ह्वः इति प्रयुक्तं. यथा विश्वपः इति भवति तद्वत्. उदाह्रियते निह्वयते. मूले तु एकमेव उदाहरणं दत्तं वर्तते निपूर्वकतया. व्याख्यात्रा सम्पूर्वकतया उपवि इत्येतत् पूर्वकतया अपि एकमेकम् उदाहरणं प्रदत्तं वर्तते. एवं खलु. तत्र कथयति संह्वयते, उपह्वयते, विह्वयते. अपि च तत्र उच्यते व्याख्यात्रा अकर्तृभिप्रायार्थमिदं. नाम तत्र वस्तुतः अयं धातुः ङित्वात् उभयपदी, परस्मैपदी अपि आत्मनेपदी अपि. तर्हि ङित्वादेव अकर्मकत्वे सिद्धे एतेषु उपसर्गेषु सत्सु अकर्तृभिप्रायं क्रियाफलं यदा तदा अपि आत्मनेपदत्वमेव भवतु, परस्मैपदत्वं न भवतु इति एतदर्थम् इदमात्मनेपदविधानम् आरब्धम् अथवा कृतम् इति भावः. क्रमशः सर्वाणि रूपाणि अत्र कथयामः. आदौ नि उपसर्गपूर्वकतया कथयामः. निह्वयते, निह्वयेते, निह्वयन्ते, निह्वयसे, निह्वयेथे, निह्वयध्वे, निह्वये, निह्वयावहे, निह्वयामहे. एवं खलु. लिटि निजुहुवे, निजुहुवाते, निजुहुविरे, निजुहुविषे, निजुहुवाथे, निजुहुविड्ढे, निजुहुवे, निजुहुविवहे, निजुहुविमहे. लुटि निह्वाता, निह्वातारौ, निह्वातारः, निह्वातासे, निह्वातासाथे, निह्वाताध्वे, निह्वाताहे, निह्वातास्वहे, निह्वातास्महे. ततः लृटि निह्वास्यते, निह्वास्येते, निह्वास्यन्ते, निह्वास्यसे, निह्वास्येथे, निह्वास्यध्वे, निह्वास्ये, निह्वास्यावहे, निह्वास्यामहे. ततः लोटि निह्वयतां, निह्वयेतां, निह्वयन्तां,
निह्वयस्व निह्वयेथां निह्वयध्वं निह्वयै निह्वयावहै निह्वयामहै लङि न्यह्वयता यण भविष्यति। नि इत्येतस्य अटः अकारस्य च न्यह्वयेतां न्यह्वयन्त न्यह्वयथाः न्यह्वयेथां न्यह्वयध्वं न्यह्वये न्यह्वयावहि न्यह्वयामहि विधिनिङि निह्वयेत निह्वयेयातां निह्वयेरन् निह्वयेथाः निह्वयेयाथां निह्वयेध्वं निह्वयेय निह्वयेवहि निह्वयेमहि आशीलिङ्गि निह्वासीष्ट निह्वासीयास्तां निह्वासीरन् निह्वासीष्ठाः निह्वासीयास्थां निह्वासीध्वं निह्वासीय निह्वासीवहि निह्वासीमहि लुङि न्यह्वत न्यह्वेतां न्यह्वन्त न्यह्वथाः न्यह्वेथां न्यह्वध्वम् एवं खलु। ततः न्यह्वे न्यह्वावहि न्यह्वामहि एवं खलु। इति अङः पक्षे चलेरङः पक्षे अङभावपक्षे तु न्यह्वास्ता न्यह्वासातां न्यह्वासत न्यह्वास्थाः न्यह्वासाथां न्यह्वाध्वं न्यह्वासि न्यह्वास्वहि न्यह्वास्महि इति भुवादिगणे विशेषः दृष्टः आसीत् खलु। अस्तु लृङि न्यह्वास्यत न्यह्वास्येतां न्यह्वास्यन्त न्यह्वास्यथाः न्यह्वास्येथां न्यह्वास्यध्वं न्यह्वास्ये न्यह्वास्यावहि न्यह्वास्यामहि इमानि अत्र रूपाणि भवन्ति। समीचीनं। ततः सम उपसर्गपूर्वकतया अपि रूपाणि वदामः। व्याख्यात्रा एकं रूपं दत्तमस्ति संह्वयते निसमुपविभ्यो एव। तत्र लटि संह्वयते संह्वयेते संह्वयन्ते संह्वयसे संह्वयेथे संह्वयध्वे संह्वये संह्वयावहे संह्वयामहे लिटि संजुहुवे संजुहुवाते संजुहुविरे संजुहुविषे संजुहुवाथे संजुहुविध्वे संजुहुवे संजुहुविवहे संजुहुविमहे लुटि संह्वाता संह्वातारौ संह्वातारः संह्वातासे संह्वातासाथे संह्वातध्वे संह्वाताध्वे संह्वाताहे संह्वातास्वहे संह्वातास्महे लृटि संह्वास्यते संह्वास्येते संह्वास्यन्ते संह्वास्यसे संह्वास्येथे संह्वास्यध्वे संह्वास्ये संह्वास्यावहे संह्वास्यामहे लोटि संह्वयतां संह्वयेतां संह्वयन्तां संह्वयस्व संह्वयेथां संह्वयध्वं संह्वयै संह्वयावहै संह्वयामहै लङि समह्वयत समह्वयेतां समह्वयन्त समह्वयथाः समह्वयेथां समह्वयध्वं समह्वये समह्वयावहि समह्वयामहि विधिनिङि संह्वेत संह्वेयातां संह्वेरन् संह्वयेथाः संह्वयेयाथां संह्वयेध्वं संह्वयेय संह्वयेवहि संह्वयेमहि ततः आशीर्लिङ्गि
संह्वासीष्ट संह्वासीयास्तां संह्वासीरन् संह्वासीष्ठाः संह्वासीयास्थां संह्वासीध्वम् संह्वासीय संह्वासीवहि संह्वासीमहि। लुङि च्ले रङः पक्षे समह्वत समह्वेतां समह्वन्त समह्वथाः समह्वेथां समह्वध्वम् समह्वे समह्वावहि समह्वामहि। आत्मनेपदपक्षे क्षन्तव्यः आत्मनेपदपक्षे एव सर्वात्मना, परन्तु अङ्गभावपक्षे समह्वास्त समह्वासातां समह्वासत समह्वास्थाः समह्वासाथां समह्वाध्वम् समह्वासि समह्वास्वहि समह्वास्महि। लृङि समह्वास्यत समह्वास्येतां समह्वास्यन्त समह्वास्यथाः समह्वास्येथां समह्वास्यध्वम् समह्वास्ये समह्वास्यावहि समह्वास्यामहि। इमानि अत्र रूपाणि भवन्ति। अग्रे उप इति उपसर्गः अपि अस्ति सूत्रे, अतः तत्पूर्वकत्वादपि रूपाणि अत्र वदामः। उपह्वयते उपह्वयेते उपह्वयन्ते उपह्वयसे उपह्वयेथे उपह्वयध्वे उपह्वये उपह्वयावहे उपह्वयामहे। ततः लिटि उपजुहुवे उपजुहुवाते उपजुहुविरे उपजुहुविषे उपजुहुवाथे उपजुहुविड्ढे उपजुहुवे उपजुहुविवहे उपजुहुविमहे। ततः लुटि उपह्वाता उपह्वातारौ उपह्वातारः उपह्वातासे उपह्वातासाथे उपह्वाताध्वे उपह्वाताहे उपह्वातास्वहे उपह्वातास्महे। ततः लृटि उपह्वास्यते उपह्वास्येते उपह्वास्यन्ते उपह्वास्यसे उपह्वास्येथे उपह्वास्यध्वे उपह्वास्ये उपह्वास्यावहे उपह्वास्यामहे। लोटि उपह्वयताम् उपह्वयेताम् उपह्वयन्ताम् उपह्वयस्व उपह्वयेथाम् उपह्वयध्वम् उपह्वयै उपह्वयावहै उपह्वयामहै। ततः लङि उपाह्वयत उपाह्वयेताम् उपाह्वयन्त उपाह्वयस्व उपाह्वयेथाम् उपाह्वयध्वम् उपाह्वयै उपाह्वयावहै उपाह्वयामहै। ततः लङि उपाह्वयत उपाह्वयेताम् उपाह्वयन्त उपाह्वयथाः उपाह्वयेथाम् उपाह्वयध्वम् उपाह्वये उपाह्वयावहि उपाह्वयामहि। ततः विधिनिः उपह्वयेत उपह्वयेयाताम् उपह्वयेरन् उपह्वयेथाः उपह्वयेयाथाम् उपह्वयेध्वम् उपह्वयेय उपह्वयेवहि उपह्वयेमहि। आशीर्लिङ्गि उपह्वासीष्ट उपह्वासीयास्ताम् उपह्वासीरन् उपह्वासीष्ठाः उपह्वासीयास्थाम् उपह्वासीध्वम् उपह्वासीय उपह्वासीवहि उपह्वासीमहि इति बहुवचने उत्तमे। लुङि चङः पक्षे अङः पक्षे उपाह्वत उपाह्वेताम् उपाह्वन्त उपाह्वथाः उपाह्वेथाम् उपाह्वध्वम् उपाह्वे उपाह्वावहि उपाह्वामहि। अङभावपक्षे
उपाह्वास्त उपाह्वासाताम् उपाह्वासत उपाह्वास्थाः उपाह्वासाथाम् उपाह्वाध्वम् उपाह्वासि उपाह्वास्वहि उपाह्वास्महि लृङि उपाह्वास्यत उपाह्वास्येताम् उपाह्वास्यन्त उपाह्वास्यथाः उपाह्वास्येथाम् उपाह्वास्यध्वम् उपाह्वास्ये उपाह्वास्यावहि उपाह्वास्यामहि इमानि अत्र रूपाणि भवन्ति। ततः अग्रे वि इति अपि उपसर्गः सर्वान्ते पठितः, तत्पूर्वकतया अपि रूपाणि वदामः। लटि विह्वयते, विह्वयेते विह्वयन्ते विह्वयसे विह्वयेथे विह्वयध्वे विह्वये विह्वयावहे विह्वयामहे लिटि विजुहुवे विजुहुवाते विजुहुविरे विजुहुविषे विजुहुवाथे विजुहुविड्ढे विजुहे विजुहिवहे विजुहिमहे विजुवि विजुहुविवहे विजुहुविमहे खलु। लुटि विह्वाता विह्वातारो विह्वातारः विह्वातासे विह्वातासाथे विह्वाताध्वे विह्वाताहे विह्वातास्वहे विह्वातास्महे। ततः आत्मनेपदे विह्वास्यते विह्वास्येते विह्वास्यन्ते विह्वास्यसे विह्वास्येथे विह्वास्यध्वे विह्वास्ये विह्वास्यावहे विह्वास्यामहे। ततः लोटि विह्वयतां विह्वयेतां विह्वयन्तां विह्वयस्व विह्वयेथां विह्वयध्वम् विह्वयै विह्वयावहै विह्वयामहै लङि व्यह्वयत व्यह्वयेतां व्यह्वयन्त व्यह्वयथाः व्यह्वयेथां व्यह्वयध्वम् व्यह्वये व्यह्वयावहि व्यह्वयामहि विधिलिङि विह्वयेत विह्वयेयातां विह्वयेरन् विह्वयेथाः विह्वयेयाथां विह्वयेध्वम् विह्वयेय विह्वयेवहि विह्वयेमहि। ततः आशीलिङि विह्वासिष्ठ विह्वासीयास्तां विह्वासीरन् विह्वासीष्ठाः विह्वासीयास्थां विह्वासीध्वम् विह्वासीय विह्वासीवहि विह्वासीमहि। ततः लुङि अङः पक्षे स्लेरङः पक्षे व्यह्वत व्यह्वेतां व्यह्वन्त व्यह्वथाः व्यह्वेथां व्यह्वध्वम् व्यह्वे व्यह्वावहि व्यवहामहि व्यवहामहि। अङः पक्षे क्षन्तव्य अङभावपक्षे व्यह्वास्त व्यह्वासातां व्यह्वासत व्यह्वास्थाः व्यह्वासाथां व्यह्वाध्वम् व्यह्वासि व्यह्वास्वहि व्यह्वास्महि लृङि व्यह्वास्यत व्यह्वास्येतां व्यह्वास्यन्त व्यह्वास्यथाः व्यह्वास्येथां व्यह्वास्यध्वम् व्यह्वास्ये व्यह्वास्यावहि व्यह्वास्यामहि इति इमानि रूपाणि अत्र भवन्ति। इदानीम् अग्रे सूत्रं वर्तते स्पर्धायामाङः इति। स्पर्धायाम् इति सप्तम्यन्तं भवति, आङः इति तत्र पञ्चम्यन्तं भवति। एवं खलु निसमुपविभ्यो हवः इत्यतः हवः इत्यनुवर्तते, अनुदात्तङ्गित आत्मनेपदमित्यतः आत्मनेपदमिति च अनुवर्तते।
व्याख्याता सूत्रार्थं कथयति। आङ् पूर्वकात् स्पर्धाविषयकात् हेयः आत्मनेपदमित्यर्थः। उदाह्रियते कृष्णश्चाणूरमाह्वयते। एवं खलु। कथयति स्पर्धार्थम् आकारयति इत्यर्थः। स्पर्धां कुर्मः, आगच्छतु युद्धं कुर्मः, युद्धेन स्पर्धां कुर्मः इति तस्य आह्वानं करोति। अतः तत्र सभादिषु वयं कदाचित् आत्मनेपदप्रयोगं कुर्मः। इदानीम् अहम् अभ्यागतान् आह्वये, ते मञ्चमागत्य भाषणं कुर्वन्तु, अशुद्धः प्रयोगः तत्र आह्वये इति। तत्र स्पर्धा कर्तव्या इति नास्ति खलु। अतः तत्र तु परस्मैपदमेव प्रयोक्तव्यं। तदग्रे कथयन्नपि अस्ति सूचन तत्र स्पर्धायां किं पुत्रम् आह्वयति, तत्र पुत्रस्य आह्वानम् अस्ति, तत्र स्पर्धार्थम् आह्वानं नास्ति। अतः यत्र स्पर्धार्थः तत्रैव आत्मनेपदं प्रयोक्तव्यम् इति स्मर्तव्यम्। सम्यक्। रूपाणि कथयामः। आह्वयते, आह्वयेते, आह्वयन्ते, आह्वयसे, आह्वयेथे, आह्वयध्वे, आह्वये, आह्वयावहे, आह्वयामहे। लिटि आजुहुवे, आजुहुवाते, आजुहुविरे, आजुहुविषे, आजुहुवाथे, आजुहुविड्भे, आजुहुवे, आजुहुविवहे, आजुहुविमहे। लुटि आह्वाता, आह्वातारौ, आह्वातारः, आह्वातासे, आह्वातासाथे, आह्वाताध्वे, आह्वाताहे, आह्वातास्वहे, आह्वातास्महे। लृटि आह्वास्यते, आह्वास्येते, आह्वास्यन्ते, आह्वास्यसे, आह्वास्येथे, आह्वास्यध्वे, आह्वास्ये, आह्वास्यावहे, आह्वास्यामहे। लोटि आह्वयताम्, आह्वयेताम्, आह्वयन्ताम्, आह्वयस्व, आह्वयेथाम्, आह्वयध्वम्, आह्वयै, आह्वयावहै, आह्वयामहै। लङि आह्वयत, आह्वयेताम्, आह्वयन्त, आह्वयथाः, आह्वयेथाम्, आह्वयध्वम्, आह्वये, आह्वयावहि, आह्वयामहि। विधिलिङि आह्वयेत, आह्वयेयाताम्, आह्वयेरन्, आह्वयेथाः, आह्वयेयाथाम्, आह्वयेध्वम्, आह्वयेया, आह्वयेवहि, आह्वयेमहि। ततः आशीर्लिङि आह्वासीष्ट, आह्वासीयास्ताम्, आह्वासीरन्, आह्वासीष्ठाः, आह्वासीयास्थाम्, आह्वासीध्वम्, आह्वासीया, आह्वासीवहि, आह्वासीमहि। लुङि तत्र च्लेः अङः पक्षे आह्वत, आह्वेताम्, आह्वन्त, आह्वथाः, आह्वेथाम्, आह्वध्वम्, आह्वे, आह्वावहि, आह्वामहि। खलु च्लेः अङभावपक्षे, अङ्पक्षे उक्तानि अधुना अङभावपक्षे आह्वास्त, आह्वासाताम्, आह्वासत, आह्वास्थाः, आह्वासाथाम्, आह्वाध्वम्, आह्वासि, आह्वास्वहि, आह्वास्महि। एवं खलु। लृङि आह्वास्यत, आह्वास्येताम्, आह्वास्यन्त, आह्वास्यथाः, आह्वास्येथाम्, आह्वास्यध्वम्, आह्वास्ये, आह्वास्यावहे, आह्वास्यामहे, आह्वास्यावहि, आह्वास्यामहे। अन्यथा आह्वयति इति उक्तं खलु, पुत्रम् आह्वयति इति। अस्मिन् पक्षे अपि रूपाणि वदामः। लटि आह्वयति, आह्वयतः, आह्वयन्ति, आह्वयसि, आह्वयथः, आह्वयथ, आह्वयामि, आह्वयावः, आह्वयामः। लिटि आजुहाव, आजुहवतुः, आजुहुवतुः, आजुहुः, आजुहुविथ, आजुहुवथुः, आजुहुव, आजुहुव, आजुहाव, आजुहुव, आजुहुविव, आजुहुविम। लुटि आह्वाता, आह्वातारो, आह्वातारः, आह्वातासि, आह्वातास्तः, आह्वातास्त, आह्वातास्मि, आह्वातास्वः, आह्वातास्म। लृटि आह्वास्यति, आह्वास्यतः, आह्वास्यन्ति, आह्वास्यसि, आह्वास्यथः, आह्वास्यथ, आह्वास्यामि, आह्वास्यावः, आह्वास्यामः। लोटि
आह्वयतु आह्वयतात् आह्वयताम् आह्वयन्तु आह्वय आह्वयतात् आह्वयतम् आह्वयत आह्वयानि आह्वयाव आह्वयाम लङि आह्वयत् आह्वयताम् आह्वयन् आह्वयः आह्वयतम् आह्वयत आह्वयम् आह्वयाव आह्वयाम विदृङि आह्वयेत् आह्वयेताम् आह्वयेयुः आह्वयेः आह्वयेतम् आह्वयेत आह्वयेयम् आह्वयेव आह्वयेम आशिलिङि आहूयात् आहूयास्ताम् आहूयासुः आहूयाः आहूयास्तम् आहूयास्त आहूयासम् आहूयास्व आहूयास्म लुङि आहवत् आहवताम् आहवन् आहवः आहवतम् आहवत आहवम् आहवाव आहवाम लृङि आह्वास्यत् आह्वास्यताम् आह्वास्यन् आह्वास्यः आह्वास्यतम् आह्वास्यत आह्वास्यम् आह्वास्याव आह्वास्याम इति इमानि अत्र रूपाणि भवन्ति। एतत् सूत्रगतः विशेषः सम्पन्नः। अग्रिमं सूत्रमादाय अग्रिमे पाठे उपस्थिताः भवामः। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च आत्मनेपदप्रकरणस्यास्य अस्माकं क्रमे अयं नवमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः